पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनी गणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रेक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनी गणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रेक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनी गणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रेक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनी गणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रेक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनी गणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रेक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनी गणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रेक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनी गणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रेक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनी गणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनीगणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनीगणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनीगणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनीगणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनीगणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनीगणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं बिन्दुपीठसुखासीनां योगिनीगणसेवितां चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं। पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां। पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं। कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे। पञ्चविंशतिसालाढ्या श्रीचक्रपुरवासिनीं। बिन्दुपीठसुखासीनां योगिनीगणसेवितां। चतुर्भुजां रक्तवर्णां चन्द्ररेखाविभूषितां। पुण्ड्रीक्षु चापपुष्पेषु पाशां कुशलसत्यरां। चिदग्निकुण्डसम्भूतां मूलप्रकृतिरूपिणीं पञ्चप्रेतासनारूढां षोडशार्णमनुप्रियां पञ्चविंशतिनामाढ्यां भण्डासुरविमर्दिनीं कामेश्वराङ्कनिलयां राजराजेश्वरीं भजे।